प्रथमः प्रश्नः स्वपरिचयः। मम नाम वेङ्कटसुब्रमणियनः। अहं देहलीनगरे वसामि। अहं 70 वर्षीयः अस्मि। अहं वित्तकोशसेवायाः निवृत्ता अस्मि। मम पत्न्याः नाम श्रीमती भवानी। सा गृहिणी अस्ति। मम पुत्रः वैद्यः अस्ति। सः अमेरिकादेशे वसति। मम एकं पौत्रं च एकां पौत्रीं च स्तः। अहं संस्कृतं पठामि। मया संस्कृतभारत्या कोविदपरीक्षा पूर्णा। मया चित्तूरुसभायाः समर्थपरीक्षा अपि पूर्णा। अहं संस्कृतभारत्याः IIT संस्थायाः सुभाषितं संस्कृतं पाठ्यक्रमं पठामि। धन्यवादः।